क्रमध्ये स्थितां कल्याणीं कमनीयचारुमकुटां कौसुम्भवस्त्रान्दिताम् श्रीवाणी सचि पूजितां न्धरां शशिमुखीं शम्भुप्रियां सुन्दरीं शर्वाणीं शरशापमण्डितकरां शीतां सुबिम्बननां वीणागनविनोदके विरसिका विद्युद्रभासुरां कामाक्षीं करुणामयीं भगवतीं वन्दे परां दे श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभाचतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षु कोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्ड मण्डल चम्पकाशोकपुन्नागसौगन्धिकलसत्य चंद्र कुरुविन्द मणिश्रेणीकनत्कोटीरमण्डिता अष्टमीचन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकळङ्काभमृगनाभिविशेषका वदन स्मर माङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मी ीनाभोचना नव चम्पक पुष्पाभनासा दण्ड विराजिता ताराकान्ति तिरस्कारि नासा भरण भासुरा कदंब मञ्जरी क्लुप्त पूर मनोहरा भूत तप नोडुपमण्डल पद्मरागसि राजस्य परिभाविका